श्री चंद्रशेखरेन्द्र सरस्वती विश्वविद्यालयस्य कुलाधिपतयः जीवनोपयोगी प्रतिष्ठित पदप्राप्ति प्रयुक्तार्पित शुभ्र यशस्काः नवनवान्यत्रानुल्लिखित दर्शन शास्त्रीय सिद्धांत प्रकाशकाः दर्शन शास्त्रे परिवर्धित कतिपय शतसंख्याक षट्शिष्य कदंबाः भगवती कामाक्षाराधन तत्प्रसादाप्त समस्त सारस्वत वैभवाः पद्मश्री विभूषिताः श्रीमन्तः प्रोफेसर वेंपटि कुटुंब शास्त्री चरणाः विराजमानाः सन्ति। तेषां करुणालयानां चरणेषु सभापक्षतः मत्पक्षतश्च नतिकतयः समर्प्यन्ते। तत्सन्निधौ वेंकटेश्वर विश्वविद्यालयस्य कुलपतयः सरस्वती समुपासकाः वैदिक परंपरा संरक्षण तत्पराः श्रीमन्तः प्रोफेसर राणी सदाशिवमूर्ति वर्याः विराजन्ते। तेषां महोदयानां